राम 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 सर्वेभ्यः। वेलकम टू लर्निंग टू चैंट श्रीमन् नारायणीयम क्लास 80। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। श्रीकान्तो मातुलो यस्य जननी सर्वमङ्गला, जनकः शङ्करो देवः तं वन्दे कुञ्जराननं। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं, राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। We shall start with revision from 44.1. Yeah, you can begin. गूढं वसुदेवगिरा कर्तुन्ते निष्क्रियस्य संस्कारान् हृत्कतहोरा तत्त्वः गर्गमुनिस्त्वद्गृहं विभो गतवान्। नन्दोऽथ नन्दितात्मा वृन्दिष्टं मानयन्नमुयमिनां मन्दस्मितार्द्रमूचे त्वत्संस्कारान् विधातुमुत्सुकधीः। यदुवंशाचार्यत्वात् सुनिभृतमिदमार्यकार्यमिति कथयन् गर्गो निर्गतपुलकः चक्रे तव साग्रजस्य नामानि। कथमस्य नाम कुर्वे सहस्रनाम्नो ह्यनन्तनाम्नो वा इति नूनं गर्गमुनिः चक्रे तव नाम रहसि विभो। कृषिधातुणकाराभ्यां सत्तानन्दात्मताङ्किलाभिलपत् जगदघकर्षित्वं वा कथय दृशिः कृष्णनाम ते व्यतनोत्। अन्यांश्च नामभेदान् व्याकुर्वन्नग्रजे च रामादीन् अतिमानुषानुभावं न्यगतत्वामप्रकाशयन् पित्रे। स्निह्यति यस्तव पुत्रे मुह्यति सनमायिकैः पुनः शोकैः, द्रुह्यति यः स तु नश्येत् इत्यवदत्ते महत्त्वं ऋषिवर्यः। जेष्यति बहुतर दैत्यान् नेष्यति निजबन्धुलोकममलपदं, श्रोष्यसि सुविमलकीर्तिः अस्येति भवद्विभूतिमृषिरुचे। अमुनैव सर्वदुर्गं तरितास्थकृतास्थमत्र तिष्ठत्वं, हरिरेवेत्यनभिलपन् इत्यादि त्वामवर्णयत् स मुनिः। गर्गेऽथ निर्गतेऽस्मिन् नन्दितनन्दादिनन्द्यमानस्त्वं, मद्गदमुद्गतकरुणः निर्गमय श्रीमरुत्पुराधीश। इति श्रीमन्नारायणीये जातकर्म नामकरणवर्णनं नाम चतुश्चत्वारिंशत्तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन् नमस्ते। गुड। पञ्चचत्वारिंशत्तमं दशकं मादिनी अमोघ अयि सबलमुरारे। अयि सबलमुरारे पाणिजानुप्रचारैः किमपि भवनभागां भूषयन्तौ भवन्तौ चलितचरणकञ्जौ मञ्जुमञ्जीरशिञ्जाश्रवणकुतुकभाजौ चेरतुश्चारुवेगात् मृदु मृदु विहसन्ता उन्मिषत्तन्तवन्तौ वदनपतितकेशौ दृश्यपादाब्जदेशौ भुजगलितकरान्तव्यागलत्कङ्कणाङ्कौ व्यालगत् भुजगलितकरान्तव्यालगत्कङ्कणाङ्कौ मतिमहरतमुच्चैः पश्यतां विश्वनृणाम् अनुसरति जनौखे
कौतुकव्याकुलाक्षे किमपि कृतनिनादं व्याहसन्तौ द्रवन्तौ वलितवदनपद्मं पृष्ठतो दत्तदृष्टी किविव न विदधाथे कौतुकं वासुदेव द्रुतगतिषु पतन्ता उत्थितौ लिप्तपङ्कौ दिवि मुनिभिरपङ्कैः सस्मितं वन्द्यमानौ द्रुतमथ जननीभ्यां सानुकम्पं गृहीतौ मुहुरपि परिरब्धौ द्राग्युवां चुम्बितौ च। We go to shloka 5. Arjun, can you repeat after me? Snuta स्नुता स्नुता कुचभरम् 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 अंके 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 धारयन्ति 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 भवन्तम् भवन्तं भवन्तं तरलमति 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 यशोदा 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 तन्यदा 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 धन्य धन्या धन्य धन्या धन्य धन्या कपट पशुप कपट पशुप मध्ये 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 मुग्धहास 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 अंकुरन्ते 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 दशन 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 मुकुलहृद्यम् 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 वीक्ष्य वक्त्रम् वीक्ष्य वक्त्रम् वीक्ष्य वक्त्रम् जहर्ष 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 स्नुतकुचभरमङ्के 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 धारयन्ती भवन्तम् धारयन्ती भवन्तम् धारयन्ती भवन्तम् तरलमति यशोदा तरलमति यशोदा तरलमति यशोदा तन्यदा धन्य धन्या तन्यदा धन्य धन्या तन्यदा धन्य धन्या कपट पशुप मध्ये कपट पशुप मध्ये कपट पशुप मध्ये मुग्धहासाङ्कुरन्ते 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 दशनमुकुलहृद्यम् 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 वीक्ष्य वक्त्रम् जहर्ष वीक्ष्य वक्त्रं जहर्ष वीक्ष्य वक्त्रं जहर्ष स्नुतकुचभरमङ्के धारयन्ती भवन्तम् स्नुतकुचभरमङ्के धारयन्ती भवन्तम् स्नुतकुचभरमङ्के धारयन्ती भवन्तम्
तरलमति यशोदास्तन्यदा धन्य धन्या तरलमति यशोदास्तन्यदा धन्य धन्या तरलमति यशोदास्तन्यदा धन्य धन्या कपट पशुपमध्ये मुग्धः साङ्कुरन्ते कपटपशुपमध्ये मुग्धः साङ्कुरन्ते कपटपशुपमध्ये मुग्धः साङ्कुरन्ते दशनमुकुलहृद्यं वीक्ष्य वक्त्रञ्जहर्ष दशनमुकुलहृद्यं वीक्ष्य वक्त्रञ्जहर्ष दशनमुकुलहृद्यं वीक्ष्य वक्त्रञ्जहर्ष स्नुतकुचभरमङ्के धारयन्ती भवन्तं तरलमति यशोदास्तन्यदा धन्य धन्या कपटपशुपमध्ये मुग्धः साङ्कुरन्ते दशनमुकुलहृद्यं वीक्ष्य वक्त्रञ्जहर्ष Good. Shloka 6 Amogha. तदनु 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 चरणचारी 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 दारकैः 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 साकमारात् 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 निलयततिषु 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 खेलन् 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 बालचापल्य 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 शाली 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 भवनशुक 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 विडालान् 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 वत्सकांश्च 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 अनुधावन् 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 कथमपि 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 कृतहासैः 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 गोपकैः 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 वारितो भूः वारितो भूः वारितो भूः तदनु च चरणचारी तदनुचरणचारी ऋषिता तदनुचरणचारी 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 दारकैः साकमारात् दारकैः साकमारात् दारकैः साकमारात् निलयततिषु खेलन् निलजततिषु खेलन् निलजततिषु खेलन् बालचापल्यशाली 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 भवनशुकविडालान्
भवनशुकविडालान् भवनशुकविडालान् वत्सकांश्चानुधावन् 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 कथमपि कृतहासैः कथमपि कृतहासैः कथमपि कृतहासैः गोपकैर्वारितो भूः गोपकैर्वारितो भूः गोपकैर्वारितो भूः तदनुचरणचारी दारकैः साकमारात् तदनुचरणचारी दारकैः साकमारात् तदनुचरणचारी दारकैः साकमारात् निलयततिषु खेलन् बालचापल्यशाली निलजततिषु खेलन् बालचापल्यशाली निलजततिषु खेलन् बालचापल्यशाली भवनशुकविडालान् वत्सकांश्चानुधावन् भवनशुकविडालान् वत्सकांश्चानुधावन् भवनशुकविडालान् वत्सकांश्चानुधावन् कथमपि कृतहासैर्गोपकैर्वारितो भूः कथमपि कृतहासैर्गोपकैर्वारितो भूः कथमपि कृतहासैर्गोपकैर्वारितो भूः तदनुचरणचारी दारकैः साकमारात् निलजततिषु खेलन् बालचापल्यशाली भवनशुकविडालान् वत्सकांश्चानुधावन् कथमपि कृतहासैर्गोपकैर्वारितो भूः Good. Shloka 7, Rishita. हलधर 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 सहितस्त्वं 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 यत्र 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 उपयातः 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 विवश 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 पतित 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 नेत्राः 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 तत्र तत्रैव तत्र तत्रैव तत्र तत्रैव गोप्यः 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 विगलित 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 गृहकृत्याः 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 विस्मृत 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 अपत्यभृत्याः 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 मुरहर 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 मुहुरत्यन्त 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 आकुलाः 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 नित्यमासन् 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 हलधरसहितस्त्वं
हलधरसहितस्त्वं यत्र यत्रोपयातः यत्र यत्रोपयातः विवशपतितनेत्राः विवशपतितनेत्राः तत्र तत्रैव गोप्यः तत्र तत्रैव गोप्यः विगलितगृहकृत्याः विगलितगृहकृत्याः विस्मृतापत्यभृत्याः विस्मृतापत्यभृत्याः मुरहरमुहुरत्यन्त मुरहरमुहुरत्यन्त आकुला नित्यमासन् आकुला नित्यमासन् हलधरसहितस्त्वं यत्र यत्रोपयातः हलधरसहितस्त्वं यत्र यत्रोपयातः हलधरसहितस्त्वं यत्र यत्रोपयातः विवशपतितनेत्रास्तत्र तत्रैव गोप्यः विवशपतितनेत्रास्तत्र तत्रैव गोप्यः विवशपतितनेत्रास्तत्र तत्रैव गोप्यः विगलितगृहकृत्या विस्मृतापत्यभृत्याः विगलितगृहकृत्या विस्मृतापत्यभृत्याः विगलितगृहकृत्या विस्मृतापत्यभृत्याः When we join the third line, the visarga vanishes, or else while splitting and telling, it is the visarga is there, or else when we tell it together, the visarga lopa happens. Murahara muhuratyantakula nityamasan मुरहरमुहुरत्यन्ताकुला नित्यमासन् मुरहरमुहुरत्यन्ताकुला नित्यमासन् हलधरसहितस्त्वं यत्र यत्रोपयातः विवशपतितनेत्रास्तत्र तत्रैव गोप्यः विगलितगृहकृत्या विस्मृतापत्यभृत्याः मुरहरमुहुरत्यन्ताकुला नित्यमासन्. Very good. In the previous shloka, the third line, we were asking whether it is Bhavanashuka Vidalan or Vilalan. I think SN Shastri also has Vilalan. Vidala, Vilala, Bidala, all of them mean cat only. So there is no difference in meaning. There is not even a slight difference in meaning. So we can use both the pathas, both are fine. Usually Vidala is cat, but there it is given as Vilala. It is okay. Both are fine. Both the pathas are fine. Whichever you can follow either. We'll go to shloka 8, Arjun. Pratinava Navanitam नवनीतं Gopika गोपिका Dattamichan दत्तमिच्छन् Kalapadam कलपदं Upagayan उपगायन्
उपगायन् कोमलं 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 क्वापि नृत्यन् क्वापि नृत्यन् क्वापि नृत्यन् सदययुवति सदययुवति लोकैः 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 अर्पितम् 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 सर्पिरश्नन् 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 क्वचन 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 नवविपक्वम् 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 दुग्धमपि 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 आपिबस्त्वम् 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 प्रतिनवनवनीतम् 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 गोपिका दत्तमिच्छन् गोपिका दत्तमिच्छन् गोपिका दत्तमिच्छन् कलपदमुपगायन् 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 कोमलं क्वापि नृत्यन् कोमलं क्वापि नृत्यन् कोमलं क्वापि नृत्यन् सदययुवति लोकैः सदययुवति लोकैः सदययुवति लोकैः अर्पितं सर्पिरश्नन् अर्पितं सर्पिरश्नन् अर्पितं सर्पिरश्नन् क्वचन नवविपक्वम् क्वचन नवविपक्वम् क्वचन नवविपक्वम् दुग्धमप्यापिबस्त्वम् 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 प्रतिनवनवनीतं गोपिका दत्तमिच्छन् प्रतिनववनवि प्रतिनववन प्रतिनवनव twice नव प्रतिनवनवनीतं प्रतिनवनवनीतं गोपिका दत्तमिच्छन् प्रतिनवनवनीतं गोपिका दत्तमिच्छन् कलपदमुपगायन् कोमलं क्वापि नृत्यन् कलपदमुपगायन् कोमलं क्वापि नृत्यन् कलपदमुपगायन् कोमलं क्वापि नृत्यन् सदययुवति लोकैरर्पितं सर्पिरश्नन् सदययुवति लोकैरर्पितं सर्पिरश्नन् सदययुवति लोकैरर्पितं सर्पिरश्नन् क्वचन नवविपक्वं दुग्धमप्यापिबस्त्वम् क्वचन नवविपक्वं दुग्धमप्यापिबस्त्वम् क्वचन नवविपक्वं दुग्धमप्यापिबस्त्वम् प्रतिनवनवनीतं गोपिका दत्तमिच्छन् कलपदमुपगायन् कोमलं क्वापि नृत्यन् सदययुवति लोकैरर्पितं सर्पिरश्नन् क्वचन नवविपक्वं
क्वन् दुग्धमप्यापिबस्त्वम् Good. Shloka 9, Amogha. Yeah, in the previous, it is apibastvam. Api plus apibaha. That's how the padacheda is here. Shloka 9, Amogha. Mama khalo मम खलु baligehe बलिगेः yachanam याचनं jatamastam जातमास्तां iha punaha इह पुनः abalanam अबलानाम् agrataha अग्रतः naiva kurve नैव कुर्वे iti vihitamatihi इति विहितमतिः kindeva किन्देव सन्त्यज्य yajñam याज्ञाम् दधिघृतम् aharastam अहरस्त्वम् charuna चारुणा choranena चोरणेन mama khalu baligehe मम खलु बलिगेः yachanam jatamastam याचनं जातमास्ताम् iha punarabalanam इह पुनरबलानाम् agrato naiva kurve अग्रतो नैव कुर्वे iti vihitamatihi kim इति विहितमतिः किम् deva santyajya yajñam देव सन्त्यज्य याज्ञाम् This last word here, you have to be very careful with pronouncing. This yach is the first syllable. Second is nyam. So you should not say yan nyam. You should not put the nya and cha later. Usually that is easier to pronounce, and we see it in a lot of places. Whenever the anuswara comes, then before cha, if the anuswara comes, you say the nya before that, tan cha and all that. So you should not say yan cham. You should not say that way. You say yach first and then nyam. So if you when you want to practice, you have to say yach nyam. Yach nyam. It's a little difficult. It is not, your tongue doesn't flow smoothly there, but that is how it has to be pronounced. Yach nyam. Then dadhighritamaharastvam. दधिघृतमहरस्त्वम् Charuna choranena. चारुणा चोरणेन Mama khalu baligehe yachanam jatamastam मम खलु बलिगेः
याचनं जातमास्तां मम खलु बलिगेः याचनं जातमास्ताम् इह पुनरबलानामग्रतो नैव कुर्वे इह पुनरबलानामग्रतो नैव कुर्वे इह पुनरबलानामग्रतो नैव कुर्वे इति विहितमतिः किन्देव सन्त्यज्य याज्ञाम् इति विहितमतिः किन्देव सन्त्यज्य याज्ञाम् इति विहितमतिः किन्देव सन्त्यज्य याज्ञाम् दधिघृतमहरस्त्वं चारुणाचोरणेन दधिघृतमहरस्त्वं चारुणाचोरणेन दधिघृतमहरस्त्वं चारुणाचोरणेन मम खलु बलिगेः याचनं जातमास्ताम् इह पुनरबलानामग्रतो नैव कुर्वे इति विहितमतिः किन्देव सन्त्यज्य याज्ञाम् दधिघृतमहरस्त्वं चारुणाचोरणेन श्लोका 10 हृषिता तव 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 दधिघृतमोषे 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 घोष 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 योषा जनानां योषा जनानां योषा जनानाम् अभजत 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 हृदि रोषः हृदि रोषः हृदि रोषः नावकाशं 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 न शोकः न शोकः न शोकः हृदयमपि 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 मुषित्वा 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 हर्षसिन्धौ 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 न्यधास्त्वं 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 स मम शमय स मम शमय स मम शमय रोगान् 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 वातगेह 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 अधिनाथ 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 तव दधिघृतमोषे तव दधिघृतमोषे तव दधिघृतमोषे घोषयोषा जनानां घोषयोषा जनानां घोषयोषा जनानाम् अभजत हृदि रोषः अभजत हृदि रोषः अभजत हृदि रोषः नावकाशन्न शोकः नावकाशन्न शोकः नावकाशन्न शोकः हृदयमपि मुषित्वा हृदयमपि मुषित्वा हृदयमपि मुषित्वा हर्षसिन्धौ न्यधास्त्वं
हर्षसिन्धौ न्यधास्त्वं हर्षसिन्धौ न्यधास्त्वं समम शमय रोगान् समम शमय रोगान् समम शमय रोगान् वातगेहाधिनाथ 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 तव दधिघृतमोषे घोषयोषा जनानाम् तव दधिघृतमोषे घोषयोषा जनानां तव दधिघृतमोषे घोषयोषा जनानाम् अभजत हृदि रोषो नावकाशन्न शोकः अभजत हृदि रोषो नावकाशन्न शोकः अभजत हृदि रोषो नावकाशन्न शोकः हृदयमपि मुषित्वा हर्षसिन्धौ न्यधास्त्वम् हृदयमपि मुषित्वा हर्षसिन्धौ न्यधास्त्वं हृदयमपि मुषित्वा हर्षसिन्धौ न्यधास्त्वं समम शमय रोगान् वातगेहाधिनाथ समम शमय रोगान् वातगेहाधिनाथ समम शमय रोगान् वातगेहाधिनाथ तव दधिघृतमोषे घोषयोषा जनानाम् अभजत हृदि रोषो नावकाशन्न शोकः हृदयमपि मुषित्वा हर्षसिन्धौ न्यधास्त्वं समम शमय रोगान् वातगेहाधिनाथ Good. इति श्रीमन्नारायणीये इति श्रीमन्नारायणीये इति श्रीमन्नारायणीये श्रीकृष्णस्य श्रीकृष्णस्य बालक्रीडावर्णनम् बालक्रीडावर्णनम् श्रीकृष्णस्य बालक्रीडावर्णनं नाम श्रीकृष्णस्य बालक्रीडावर्णनं नाम श्रीकृष्णस्य बालक्रीडावर्णनं नाम पञ्चचत्वारिंशत्तमम् पञ्चचत्वारिंशत्तमम् दशकं समाप्तम् दशकं समाप्तम् इति श्रीमन्नारायणीये श्रीकृष्णस्य बालक्रीडावर्णनं नाम पञ्चचत्वारिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते Shri Krishna Bala Krida also you can say. Krishnasya is not required. Krishna Bala Krida. This ending phrase where it describes the Dashakam is not consistent. Each book has different sampradayas. It's not written by Bhattatriya or anything. We are just trying to describe that Dashakam with a couple of words or in one single pada or something. So that is not how it works. Krishnan sir, Mahodaya, you are saying there are two more shlokas. I think there will be prakshipta shlokas. They might have been added. I don't think it is there in Bhattatriya's. So if I will look into it, I think some books have it. Because the count for Narayaniam, it differs from 1034 to 1036. Maybe these are those two shlokas which are the difference. So if I see it somewhere, and then maybe if it looks nice, I will add it. But I have seen this in some other book. I have read these two extra shlokas in some Dashakam, but it doesn't seem like Bhattatriya has composed it. Slightly the style is different. Anyway, I will see that shloka, and I will. You can send me a photo in the mail also. I have it in some other book also, but just to see if the shlokas are same, you can send me a
photo over mail, and then I'll just look into it. And if required, I will append it to this at the next class or sometime. Now I will repeat this Dashakam, and then we will go to new Dashakam. We will see a couple of shlokas and new Dashakam. I will just repeat this Dashakam now itself. Dashakam 45. अथ पञ्चचत्वारिंशत्तमं दशकम् अयि सबलमुरारे पाणिजानुप्रचारैः किमपि भवनभागान् भूषयन्तौ भवन्तौ चलितचरणकञ्जौ मञ्जुमञ्जीरशिञ्चाश्रवणकुतुकभाजौ चेरतुश्चारुवेगात् मृदु मृदु विहसन्तावुन्मिषद्दन्तवन्तौ वदनपतितकेशौ दृश्यपादाब्जदेशौ भुजगलितकरान्तव्यालगत्कङ्कणाङ्कौ मतिमहरतमुच्चैः पश्यतां विश्वनृणाम् अनुसरति जनौघे कौतुकव्याकुलाक्षे किमपि कृतनिनादं व्याहसन्तौ द्रवन्तौ वलितवदनपद्मं पृष्ठतो दत्तदृष्टि किमिव न विदधाथे कौतुकं वासुदेव द्रुतगतिषु पतन्तावुत्थितौ लिप्तपङ्कौ दिवि मुनिभिरपङ्कैः सस्मितं वन्द्यमानौ द्रुतमथ जननीभ्यां सानुकम्पं गृहीतौ मुहुरपि परिरब्धौ द्राग्युवाञ्चुम्बितौ च स्नुतकुचभरमङ्के धारयन्ती भवन्तं तरलमति यशोदास्तन्यदा धन्यधन्या कपटपशुपमध्ये मुग्धहासाङ्कुरन्ते दशनमुकुलहृद्यं वीक्ष्य वक्त्रञ्जहर्ष तदनुचरणचारी दारकैः साकमारात् निलयततिषु खेलन् बालचापल्यशाली भवनशुकविडालान् वत्सकांश्चानुधावन् कथमपि कृतहासैर्गोपकैर्वारितो भूः हलधरसहितस्त्वं यत्र यत्रोपयातः विवशपतितनेत्रास्तत्र तत्रैव गोप्यः विगलितगृहकृत्या विस्मृतापत्यभृत्याः मुरहरमुहुरत्यन्ताकुला नित्यमासन् प्रतिनवनवनीतं गोपिका दत्तमिच्छन् कलपदमुपगायन् कोमलं क्वापि नृत्यन् सदय युवति लोकैरर्पितं सर्पिरश्नन् क्वचन नवविपक्वं दुग्धमप्यापि बस्त्वम् मम खलु बलिगेहे याचनं जातमास्ताम् इह पुनरबलानामग्रतो नैव कुर्वे इति विहितमतिः किन्देव सन्त्यज्य याज्ञाम् दधिघृतमहरस्त्वं चारुणा चोरणेन तव दधिघृतमोषे घोषयोषा जनानाम् अभजत हृदि रोषो नावकाशन्न शोकः हृदयमपि मुषित्वा हर्षसिन्धोऽन्यधास्त्वं सममशमय रोगान् वातगेहाधिनाथ इति श्रीमन्नारायणीये श्रीकृष्णस्य बालक्रीडावर्णनं नाम
पञ्चचत्वारिंशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन् नमस्ते 46th dashakam amogha repeat. So this chandas is Viyogini. I'm not sure if you have seen this. We saw Vamshastha, we saw something else. This 10, 11 letters. We saw one chandas which had the first pada and the third pada. First and third padas will have one kind of letter count. The second and fourth padas will have a different letter count. So here it is 10 and 11. That is 10, 11, 10, 11. That's how the chandas will go. It's very small compared to the others that we have learned. Very, very small. Short chandas. Amogha. Ayideva. Ajideva, Ajideva, Purakila. Purakila, Purakila, Tvayi. Tvaji, Tvaji, Swayamuttana. Swayamuttana, Swayamuttana, Shaye. Shaje, Shaje, Stanandhaye. Stanandhaye, Stanandhaye, Parijrimbhanataha. Parijrimbhanataha, Parijrimbhanataha, Vyapavrite. Vyapavrite, Vyapavrite, Vadane Vishwam. Vadane Vishwam, Vadane Vishwam, Achashtavallavi. Achashtavallavi, Achashtavallavi, Ayideva Purakilatvayi. Ajideva Purakilatvayi, Ajideva Purakilatvayi, Swayamuttanashaye Stanandhaye. Swayamuttanashaye Stanandhaye, Swayamuttanashaye Stanandhaye, Parijrimbhanato Vyapavrite. Parijrimbhanato Vyapavrite, Parijrimbhanato Vyapavrite, Vadane Vishwamachashtavallavi. Vadane Vishwamachashtavallavi, Vadane Vishwamachashtavallavi, Ayideva Purakilatvayi. Ajideva Purakilatvayi, Ajideva Purakilatvayi, Swayamuttanashaye Stanandhaye. Swayamuttanashaye Stanandhaye, Swayamuttanashaye Stanandhaye, Parijrimbhanato Vyapavrite. Parijrimbhanato Vyapavrite, Parijrimbhanato Vyapavrite, Vadane Vishwamachashtavallavi. Vadane Vishwamachashtavallavi, Vadane Vishwamachashtavallavi, Ajideva Purakilatvayi, Swayamuttanashaye Stanandhaye, Parijrimbhanato Vyapavrite, Vadane Vishwamachashtavallavi. Good. Arjun, you hear? Rishita? Punarapi. पुनरपि
पुनर अथ बालकैः. Can you hear me? Yeah. अथ बालकैः अथ बालकैः समं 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 त्वयि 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 लीलानिरते. लीलानिरते लीलानिरते जगत्पते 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 फलसञ्चय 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 वञ्चन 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 क्रुधा. क्रुधा क्रुधा. And this krudha ukara has to be very well heard. It should not become like k. It's a little difficult. Kru u, the lip should go, ukara should come. Krudha क्रुधा क्रुधा tava तव तव mridbhojanam मृद्भोजनं मृद्भोजनं ऊचुः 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 अर्भकाः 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 पुनरप्यथ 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 बालकैः समम् बालकैः समं बालकैः समं त्वयि लीलानिरते. त्वयि लीलानिरते त्वयि लीलानिरते जगत्पते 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 फलसञ्चय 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 वञ्चनक्रुधा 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 तव मृद्भोजनम् तव मृद्भोजनं तव मृद्भोजनम् ऊचुरर्भकाः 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 पुनरप्यथ बालकैः समम् पुनरप्यथ बालकैः समं पुनरप्यथ बालकैः समं त्वयि लीलानिरते जगत्पते. त्वयि लीलानिरते जगत्पते त्वयि लीलानिरते जगत्पते फलसञ्चय वञ्चनक्रुधा फलसञ्चय वञ्चनक्रुधा फलसञ्चय वञ्चनक्रुधा तव मृद्भोजनमूचुरर्भकाः तव मृद्भोजनमूचुरर्भकाः तव मृद्भोजनमूचुरर्भकाः पुनरप्यथ बालकैः समं त्वयि लीलानिरते जगत्पते फलसञ्चय वञ्चनक्रुधा तव मृद्भोजनमूचुरर्भकाः पुनरप्यथ बालकैः समं त्वयि लीलानिरते जगत्पते फलसञ्चय वञ्चनक्रुधा तव मृद्भोजनमूचुरर्भकाः. Good. That is it for today. I will repeat these two shlokas. Happy Navaratri to everyone. Vijayadashami is on Friday. Anyway, we will not have class that day. We will have it on Saturday for Vijayadashami itself. Next Saturday, I think the attendance is lesser today. About, I think it's 50 people lesser than usual.
maybe because of Navaratri and other things. I don't know whether there is a time zone change in Europe. For change to daylight saving, maybe some people missed because of that. I do not know if daylight saving happened elsewhere. Nonetheless, see you all next week again. I will repeat these two shlokas, and some of again any Guru Dakshina or anything of that sort you want to make a donation to Vyoma, you can always do it on the website for Vijayadashmi or for any occasion you want to do some Samarpanam. Absolutely voluntary, there is nothing, no compulsion, but you can see, if you see the screen here on the Vyoma, this thing itself, you can go to I myself am a little confused now where it is. I think, okay, you go in here and then Amogha, do you know exactly? Okay, there is a teacher's panel. We go to the student In panel. the home page, in the top right side corner, it donate option is given. Here? No. Home page, not Oh, the that, my account interface. okay. I just go to sanskritfromhome.org. Here, right. Yeah. Just go to sanskritfromhome.org and you just click on donate, and then you can go here. And I think many of you have done it many times. So if you anything for any of the courses or anything, you can, for the particular course you can select, you can come down and then purpose of donation is there, course sponsor, Sambhavana, Guru Dakshina, and so on. Then you can write also. So you all know you will get the 80G here, and even in US you get benefits and tax benefits and all those things. Anyway, for those who want and who are willing and who want to do some kind of Samarpanam, you can always do it on the website. So happy Navaratri. I will just repeat these two shlokas and then we will meet again next week. Agideva pura kilatvayi swayamuttanashaye stanandhaye parijrumbhanato vyapavrite vadane vishvamachashtavallavi punarapyatha balakais samam tvayi leela nirate jagatpate phala sanchaya vanchana krudha tava mridbhojana vochurarbhakaha. This Dashakam is where Krishna shows the Vishwarupam, that is in his mouth he is showing the whole universe to Yashoda. It happens twice in Bhagavatam. So both are there in the same Dashaka here itself. He shows it twice. We know it only once, we hear it a lot of times, but it comes twice in the Bhagavatam. Once when he eats mud, and once when he is simply lying on her lap and he just opens his mouth and shows it. So yeah. Ram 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 Sarvebhya Namo Namah. But Krishna Bahodaya says minimum $100. I am not saying anything of that sort. For each one, whoever, whatever is your Shakti and whatever is your Manas, according to that. Krishna Bahodaya has a huge Manas. Sarvebhya Namo Namah. Dhanyavadaha. Agrima Saptahante Drakshyamaha. Narayana Khila Guru Bhagavan Namaste.